पुष्टानां मदगे नमो नमो भवस्य हेत्यै जगतां मदगे नमो नमो रुद्राय तथा विनेक्षेत्राणां मदगे नमो नमः सूतायाहङ्गायवनानां पदये नमो नमो रोहिताय स्थपदये वृक्षाणां पदये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पदये नमो नमो भवन्तये वारिवस्कृताय औषधीनां पदये नमो नम उच्चैर्घोजाय क्रन्दयते पत्नीनां पदये नमो नमः कृत्स्नवीराय धावते तत्पनां पदये नमः नमः सहमानाय व्याधिनीनां पदये नमो नमः भगुभाय निषङ्गिणेस्तेनां पदये नमो नमो निषङ्गिण गिरिचराय कुलुञ्चानां पदये नमो नमः इषुमभ्यो धन्वाविभ्यश्च वो नमो नमः आदन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छभ्यो विसृजभ्यश्च वो नमो नमोऽस्यभ्यो